द्वितीयस्कन्धः अथ त्रयस्त्रिंशोऽध्यायः 33rd chapter from श्लोका 1. मैत्रेय उवाच एवं निशम्य कपिलस्य वचो जनित्री सा कर्तमस्य दयिता किल देवहूतिः पुत्रस्य मोहपटलातमभिप्रणम्य तुष्टावतत्त्वविषयाङ्कितसिद्धिभूमिम् देवहूतिरुवाच अताप्यजोऽन्तःसलिलेशया भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजम् दध्यौ स्वयं यज्जठराब्जजातः विश्वस्य भवान् विदत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनीहो वितताभिसन्तिः आत्मेश्वरो तर्क्य सहस्रशक्तिः तत्त्वमृतो मे जठरेण नाथ कथं नु यस्योदरये तदासीत् विश्वं युगान्ते वटपत्रये कः ते स्वमाया शिशुरङ्घ्रिपाणः देहतन्त्रप्रशमाय पाप्मनाम् देशभाजांश विभो विभूतये यथावतारास्तव सूकरादयः
नामधेय श्रवणानुकीर्तनात् यत् प्रह्वनाद् यत् परणादपि क्वचित् स्वादोऽपि सद्यः श्रवणाय कल्पते कुतः पुनस्ते भगवन्मुदर्शनात् अहो बदश्वपचो श्वपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यम् ये पुस्तपस्ते जुहुवस्तुरार्या ब्रह्माणुचूर्णाम गृह्णन्ति ये ते त्वामहं ब्रह्म परं पुमांसम् प्रत्यक्षश्रोतस्यात्मनि संविभाव्यम् स्वतेजसा ध्वस्तगुणः प्रवाहम् वन्दे विष्णुं कपिलं वेदगर्भम् मैत्रेय उवाच पीडितो भगवानेवम् कपिलाख्यः परः पुमान् वाचा विक्लवयेत्याह मातरं मातृवत्सलः कपिल उवाच मार्गेणानेन मातस्ते येनोदितेन मे आस्थितेन परां काष्ठाम्
अतिरादवरोच्यसे श्रद्धत्वैतन्मतं मह्यम् दृष्टं यद्ब्रह्मवादिभिः येन माम् अभवं यायाम् मृत्युं पृच्छन्त्य तत्विदः मैत्रेय उवाच इति प्रदर्श्य भगवान् सतीं गतिम् स्वमात्रा ब्रह्मवादिन्या कपिलः अनुमतो ययौ सा चापि तनयोक्तेन योगादेशेन योगयुक् तस्मिन् आश्रम आपीडे सरस्वत्याः समाहिता अभीक्ष्णावगाह कपिशा कटिलान् कुटिलालकान् आत्मानं च उग्रतपसा बिभ्रति चीरिणं कृशम् प्रजापते कर्दमस्य तपो योगविजृम्भितम् स्वगार्हस्थ्यम् अनौपम्यम् चार्त्यं वैमानिकैरपि पयस्तेन निभाषय्या कान्तारुपपरिच्छदाः आसनानि च हैमानि स्पर्शाः तरणानि च
पच्चस्फटिककुभ्येषु महामारकटेषु च रक्तप्रदीपा आभान्ते ललनारक्तसंयुताः गृहोद्यानं कुसुमिते रम्यं बह्वमरद्रुमैः तद्विहङ्गमिथुनम् गायन्मत्तमधुव्रतम् यत्र प्रविष्टमात्मानं उदानुचरा जगुः वाप्यामुत्पलगन्धिन्याम् कर्दमेनोपलालितम् दीप्सिततमम् या खण्डलयोषिता किञ्चिच्चकारवदनम् पुत्रविश्लेषणातुरा वनं ब्रह्मजिते पत्यौ अपत्यविरहातुरा ज्ञाततत्त्वाप्यभुन्नष्टे वत्से गौरिव वत्सला तमेव ध्यायति देवम् अपत्यं कपिलं हरिम् बभूवाचिरतो वत्स पुत्रिका तादृशे गृहे जायते भगवत् रूपम् यदाह ध्यानगोचरम् प्रसन्नवदनम् समस्तव्यस्तचिन्तया
युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेतुना शुद्धेन तदात्मानं आत्मना विश्वतो मुखम् स्वानुभूत्या तिरोभूत माया गुण विशेषणम् ब्रह्मण्यवस्थितमतिः भगवत्यात्मसंश्रये निवृत्तजीवापत्तित्वात् केन क्लेशाप्तनिर्वृतिः नित्यारूढसमाधित्वात् परावृत्तगुणभ्रमा न सस्मार तदात्मानम् स्वप्ने दृष्टविबोधितः तद्देहः परतः पोषोऽपि अकृशश्चाद्यसम्भवात् बभो मलैरवच्छन्नः तधूम इव पावकः स्वाङ्गं तपो योगमयम् तकेशं गदाम्बरम् दैव गुप्तं न बुबुधे वासुदेव प्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाचिरतः परम् आत्मानं ब्रह्म निर्वाणम् भगवन्तं अवापः
तद्भिरासीत् पुण्यतमम् क्षेत्रं त्रैलोक्यविस्तृतम् नाम्ना सिद्धपदं यत्र सा संसिद्धिम् उपेयुषि तस्यास्तद्योगविदुता वाक्यं मध्यमभूत्सरिते श्रोतसा प्रवरा सौम्य सिद्धिदा सिद्धसेविता अपिलोपि महायोगी भगवान् पितुराक्षमाते मातरं समनुज्ञाप्य राघुदीक्षीं दिशं ययौ सिद्धचारण मुनिश्चाप्सरो गणैः सूयमानसमुद्रेण सत्तार्हणनिकेतनः आस्ते योगं समास्थाय सांख्याचार्येण विष्टुतः त्रयाणामपि लोकानां उपशान्त्यै समाहितः एतन्निगदितं तात यत्पृष्टोऽहं तवानघ कपिलस्य च संवादो देवहूत्याश्च पावनः इदम् अनुशृणोति योऽभिधत्ते कपिलमुनेर्मतम् आत्मयोगगुह्यम् भगवति कृतधीः
सुपर्णकेतौ बलवते भगवत्पदारविन्दम् स्कंदः समाप्तः।